भावः विद्यते। कार्यकारण भावयोः मध्ये कश्चन संबंधः अवश्यमेव भवति। यथा दंडेन घटः धनेन फलं धनेन स्वामी। तो धनेन स्वामी इत्यत्र किं भवति? या दंडेन घटः धनेन कुलमिति। धनेन कुलम् इत्यत्र किं भवति? तत्र कुलत्वे कुले स्वामित्वं वर्तते अथ च धने स्वत्वं वर्तते। अतः अत्र कुलनिष्ठ या धननिष्ठ यत् स्वत्वं तादृश स्वत्व निरूपित स्वामित्वं च कुले वर्तते। एवमेव अत्र वृष्टौ कार्यं भ्रष्टौ कार्यता वर्तते, संहिता पाठे च कारणता वर्तते। अतः कार्य कारणयोर्मध्ये कश्चन संबंधः अवश्यमेव स्वीकरणीयः। यतोहि कार्येण असंबद्धं कारणं कार्यं न जनयति इति सिद्धान्तः वर्तते। यथा चक्षुरेन्द्रियेण सह घटस्य प्रत्यक्षः भवति, किन्तु तदैव घटस्य प्रत्यक्षः संभवति यदा चक्षुरेन्द्रियस्य घटेन सह संबंधः जायते। घटेन सह संबंधाभावदशायां घटेन सह चक्षुरेन्द्रियस्य संबंधाभावदशायां घटस्य प्रत्यक्षं न जायते। एवञ्च कार्यकारणयोर्मध्ये अवश्यमेव कश्चन संबंधः स्वीकरणीयः। कार्येण असंबद्धं कारणं कार्यं न जनयति इति सिद्धान्तात्। प्रकृते वृष्टौ कार्यता कारणता च संहिता पाठे। अतः उभयोर्मध्ये कार्यकारण भावः अनयोः अत्रापि अवश्यमेव कश्चन संबंधः स्वीकरणीयः। तत्र कार्यकारणयोर्मध्ये यः विशेषः संबंधः तत् संबंधस्यैव द्योतकः यदा अनुभवति तदा तस्य अनोः अनुर्लक्षणे इत्यनेन सूत्रेण अनोः अनुपदार्थ अनुशब्दस्य कर्म प्रवचनीय संज्ञा। तो संहिताम् अनुप्रावर्षत इत्यत्र अनुः कार्यकारणयोः वृष्टि अथ च संहिता पाठयोर्मध्ये यः कार्यकारणभावः संबंधः तत्संबंध्य विशेषस्य ज्ञापकता वर्तते। अनौ तत्संबंध विशेषस्य ज्ञापकः वर्तते अनुः। अतः संबंध विशेषस्य ज्ञापकत्वात् अनुशब्दस्य कर्म प्रवचनीय संज्ञा जाता। कर्म प्रवचनीय संज्ञकेन अनुना सह यदा संहिता शब्दस्य संबंधः तदा संबंध प्रतियोगिवाचकात् संहिता शब्दात् द्वितीया विभक्तिरपि जाता। एवञ्च इदं लक्ष्यम् इदं वाक्यं साधुतां याति यत् संहिताम् अनुप्रावर्षत् देवः इति। अत्र अयमपि एकः विचारः वर्तते यत् संहिताम् अनुप्रावर्षत् इत्यत्र संहिता पदोत्तरया द्वितीया तस्याः द्वितीयायाः अर्थः कः? अनुशब्दस्य च द्योतकत्वम् अर्थः, अनुशब्दस्य च हेतोः अर्थः। तो अनुशब्दः हेत्वर्थकः, हेत्वर्थकस्य अनुशब्दस्य कुत्र अन्वयः, हेत्वर्थे अनुशब्दे कस्य अन्वयः इत्यपि विचारः करणीयः वर्तते। एवञ्च वैयाकरणमते कर्मप्रवचनीय संज्ञा कारणेन यदा द्वितीया भवति तदा अत्र यथा लक्षणकारणेन जाता। अतः वैयाकरणमते अत्र द्वितीयार्थः लक्ष्यलक्षणभावः द्वितीयार्थः इति कथितं वर्तते। किन्तु विसकलितानां पदार्थानाम् उपस्थितौ सति
यदा परस्पर अन्वयः भवति तदैव वाक्यार्थबोधः। अतः संहिता अम अनु प्रावर्षत इत्यादीनि पदानि सन्ति अस्मिन् वाक्ये। तो संहिता अम पद अत्र अम विभक्तेः द्वितीया विभक्तेः कः अर्थः तर्हि अवधित्वम् अर्थः। अथ च अनुशब्दस्य हेतोः अर्थः हेतुवाचकस्य अनुशब्दस्य स्वरूपेण क्रियाया निरूपकत्व संबंधेन क्रियायाम् अन्वयः। अतः संहितानिष्ठ हेतुता निरूपिता हेतुमती वृष्टि इत्यादि रीत्या शाब्दबोधः अत्र जायते। अत्र अस्मिन् सूत्रे अन्यः अपि एकः विचारः आगतः यद् अनुर्लक्षणे लक्षणशब्दस्य यथा अनुर्लक्षणे इत्यत्र लक्षणशब्दः पठितः वर्तते तथैव इत्थंभूतलक्षणे इत्यस्मिन् सूत्रेपि लक्षणशब्दः समागतः। तत्र किमर्थम् अस्मिन् सूत्रे लक्षणशब्दः गृह्यते लक्षणशब्दस्य पाठः क्रियते इत्थंभूतलक्षणे इत्यनेनैव सूत्रेण लक्षणे अर्थे अनुशब्दस्य कर्मप्रवचनीय संज्ञा संभवेन एतत् सूत्रं व्यर्थम्। अथवा अत्रैव लक्षणशब्दस्य पाठः कर्तव्यः लक्षणेथं भूताख्यान भागवीप्सासु प्रतिपन्नवः इत्यत्र लक्षणशब्दस्य पाठः न कर्तव्यः। तत्र विचार्यताम् यद् लक्षणेथं भूताख्यान इत्यस्मिन् सूत्रे यः लक्षणशब्दः सः चिह्नज्ञापकः चिह्नज्ञापकः अनुर्लक्षणे इत्यस्मिन् सूत्रे यः लक्षणशब्दः सः कारकपरः इत्यस्य किं तात्पर्यं तत्र चिह्न इत्थंभूतलक्षण इत्यस्मिन् सूत्रे चिह्नज्ञापकः लक्षणशब्दः इत्यनेन किम् आयाति तर्हि अनयोः सूत्रयोः यद् उदाहरणं दत्तं वर्तते ताभ्याम् उदाहरणाभ्यामेव स्पष्टः भविष्यति यद् किं तात्पर्यं जातम्। अनुर्लक्षण इत्यस्य सूत्रस्य यद् मया उदाहरणं दत्तं यद् संहिताम् अनुप्रावर्षत् विचारयन्तु। अत्र संहिता कारणं वर्तते संहितायां कारणता वर्तते वृष्टौ च कार्यता वर्तते अर्थात वृष्टिं प्रति संहिता पाठः कारणम्। किन्तु इत्थंभूतलक्षणे इत्यनेन सूत्रेण लक्षणस्य यद् उदाहरणं दत्तं वर्तते वृक्षं प्रति विद्योतते विद्युत्। जनाः विद्युतः अपि जानन्ति अथ च वृक्षान् अपि जानन्ति जनाः। तत्र वृक्षं प्रति विद्योतते विद्युत् इत्यत्र कृष्णपक्षरात्रौ स्वगृहे अंतस्थः यः पुरुषः सः पुरुषः रात्रौ यदा वृक्षं तस्य पुरुषस्य यदा वृक्षस्य प्रत्यक्षः भवति वृक्षस्य चक्षुरेन्द्रियेण ज्ञानं भवति तदा सः अनुमिनोति यत् विद्युत् विद्योतनं जातं। यतो हि प्रत्यक्षं प्रति आलोकस्य कारणता। घनान्धकारे यदि वृक्षस्य चक्षुरेन्द्रियेण सह प्रत्यक्षः जातः तदा अवश्यमेव तत्र आलोकः प्रकाशः स्वीकरणीयः। स च प्रकाशः कस्य तदा तत्र विद्युतनातिरिक्त अन्यस्य प्रकाशः कथमपि न संभवति। अतः विद्युतः एव तत्र प्रकाशः वर्तते। येन प्रकाशेन वृक्षस्य ज्ञानं जातं। तत्र विचारयन्तु
विद्योतन क्रिया वर्तते, विद्योतन क्रियायाः अधिकरणं किमस्ति? तो विद्योतन क्रियायाः अधिकरणम् अस्ति विद्युत्। यतो हि विद्युतः विद्युत् विद्योतनं, विद्युतः विद्युतः अधिकरणं वृक्षः, वृक्षः विद्युतः वृक्षे विद्युतः विद्युत् कारणता न वर्तते, न वा विद्युत् विद्योतनस्य कारणता वर्तते। विद्युत् विद्योतनं प्रति वृक्षः न कारणं, विद्योतनं प्रति कारणमस्ति विद्युत्, विद्युत् ज्ञानं प्रति कारणमस्ति वृक्षः। अतः यथा संहिताम् अनुप्रावर्षत् इत्यत्र वृष्टिं प्रति संहितायां कारणता वर्तते, वृष्टिं जनयति संहिता पाठः, तथा तत्र न वर्तते। तत्र नापि विद्युतं जनयति वृक्षः, नापि विद्योतनं जनयति वृक्षः। अतः विद्योतनस्यापि विद्योतननिष्ठकार्यता निरूपितापि कारणता न वृक्षे वर्तते, विद्युतनिष्ठकार्यता निरूपितापि कारणता विद्युतनिष्ठा या जन्यता तादृश जन्यता निरूपिता जनकता अपि न वृक्षे वर्तते। अतः यद्यपि वृक्षः कारणं, यद्यपि वृक्षः लक्षणं, किन्तु लक्षणभूतः वृक्षः संहिताम् अनुप्रावर्षत् इतिवत् जनकः नास्ति। अर्थात विद्युत ज्ञाने वृक्षः कारणं, वृक्षे प्रकाशं दृष्टि यदा प्रकाशः जातः तदा तेन प्रकाशेन वृक्षस्य ज्ञानम्। अतः वृक्षज्ञानं विद्युत ज्ञानस्य कारणं न तु विद्युतः। एवमेव विद्योतनं प्रति विद्युत कारणम्। एवं रीत्या तत्र अतएव उक्तं तत्र लक्षणं चिन्ह परम्। अत्र तु या ज्ञापकता वर्तते संहितामनुप्रावर्षत् इत्यत्र सा ज्ञापकता जनकता रूपा वर्तते। सा च ज्ञापकता कीदृशी अस्ति? जनकता रूपा वर्तते। अतः उभयोः लक्षणयोर्मध्ये भेदः वर्तते। अतएव उक्तं यद् अनुर्लक्षणे इत्यत्र यद लक्षणपदं विद्यते तल्लक्षणपदं कारकपरः इत्थं भूत नहीं अपि पद लक्षणे इत्थं भूताख्यान भागवीप्सासु प्रतिपरनवः इत्यस्मिन् सूत्रे यद लक्षणपदं वर्तते तद चिन्ह ज्ञापकम्। अतः उभयोर्मध्ये भेदात् लक्षणे इत्थं भूताख्यान भागवीप्सासु प्रतिपरनवः इत्यनेन सूत्रेण संहिताम् अनुप्रावर्षत् इत्यत्र कर्म प्रवचनीय संज्ञा न भवितुमर्हति। अतः इदं सूत्रम् अवश्यमेव करणीयम्। अस्मिन् सूत्रे सिद्धांत कौमुद्यां लिखितं परापि हेतौ तृतीया अनेन बाध्यते। विचारयन्तु। हेतुः इत्यपि सूत्रं वर्तते, अनुर्लक्षण इत्यपि सूत्रं वर्तते, लक्षणेत्थं भूताख्यान भागवीप्सासु प्रतिपरनवः इत्यपि सूत्रं वर्तते। हेतुसूत्रेण तृतीया प्राप्ता, तां तृतीयां प्रबाध्य कर्म प्रवचनीय संज्ञकत्वात् द्वितीया अत्र भवति। अर्थात् लक्षण शब्दः हेतु शब्दः किं समानार्थकः? यतो हि समान विषयतायामेव बाध्य बाधक भावः भवति। समान विषयतायाः अभावे कदापि कथमपि बाध्य बाधक भावः न भवितुमर्हति। तत्र किं लक्षण शब्दः हेतु शब्दः समानार्थकः, तदा अवश्यमेव लक्षण शब्दस्य हेतु शब्दस्य च मध्ये समानार्थकत्वं स्वीकरणीयं। तत्र समानार्थकत्वं कथं वर्तते तच्च श्रूयतां। यद् लक्षण शब्दः ज्ञापकपरः, लक्षणं ज्ञापकं भवति। यथा लक्षणं ज्ञापकं भवति
तथा हेतुरपि ज्ञापकं भवति। हेतुः कस्य ज्ञापकं, हेतौ कस्य ज्ञापकता, तर्हि हेतौ कार्यस्य ज्ञापकता। यथा पर्वतो वह्निमान् धूमात् इत्यत्र धूमः किमस्ति, हेतुः, तत् कार्यं किमस्ति, तत्र वह्नेः उत्पादनं वह्निज्ञानं। तो वह्निज्ञाननिष्ठ कार्यता निरूपिता या कारणता यस्मिन् धूमे वर्तते, स च धूमः वह्नेः, तस्मिन् धूमे वह्नेः ज्ञापकता वर्तते। एवं रीत्या कारणमपि हेतुः, लक्षणमपि हेतुः, भाष्यकारेण उक्तं लक्षणमपि हेतुः कार्येण, लक्षणमपि हेतुर्व्याप्तः, अर्थात् लक्षणस्यापि अर्थः हेतुः भवति। एवं तद्भाष्यरीत्या उभयोः लक्षणहेतुशब्दयोः एवं रीत्यैव समानार्थकत्वं स्वीकरणीयम्। अर्थात् यथा लक्षणे ज्ञापकता तथा हेतौ अपि ज्ञापकता, अथ च हेतुरपि निमित्तं न हि तदेव लक्षणं यद् पुनर्पुनर्लक्ष्यते, किन्तु तदपि लक्षणम् उच्यते यद् सकृदपि निमित्तत्वाय कल्पते। निमित्तपदमुपात्तम् एवञ्च निमित्तं, हेतुः, कारणं, लक्षणम्, एते सर्वे शब्दाः पर्यायवाचकाः वर्तन्ते, समानार्थकाः वर्तन्ते। सति समानार्थकत्वे, लक्षणहेतुशब्दयोः समानार्थकत्वे संहिताम् अनुप्रावर्षत इत्यत्र हेतौ इत्यनेन तृतीया प्राप्ता, तां तृतीयां बाध्य अत्र कर्मप्रवचनीय संज्ञायाः सत्वात् द्वितीयैव भवति। परन्तु लक्षण हेतु कारण इत्यनयोः मध्ये समानार्थकत्वेपि अस्ति किञ्चित् वैलक्षण्यं। तच्च वैलक्षण्यमिदं वर्तते यत् हेतुशब्दः निर्व्यापार सव्यापार उभयबोधकः भवति। अर्थात् हेतुः व्यापारवान् अपि भवति, निर्व्यापारवान् अपि भवति। कारणं सदा व्यापारवान् एव भवति। अयं भेदः अस्ति कारण हेतोर्मध्ये, हेतु कारणयोर्मध्ये अयं भेदः। हेतुः सर्वदा, हेतुः व्यापारवान् निर्व्यापारवान् इत्युभयम्। कारणञ्च सदा सर्वत्र व्यापारवान् एव भवति। अतः हेतुकारणयोर्मध्ये अयं भेदः जातः। अथ च हेतु लक्षणयोर्मध्ये कः अस्ति भेदः, तर्हि हेतुलक्षणयोर्मध्ये अयमस्ति भेदः यत् हेतुः, यस्तु सत्यमस्ति, यद् हेतुः भवति, यद् निमित्तं भवति तत् कार्यम् उत्पादयति, किन्तु हेतुरत्र ज्ञापकत्वेन प्रयुक्तः, ज्ञापकः भवति। लक्षणञ्च लक्षणे सर्वत्र जनकता इव वर्तते। लक्षणे जनकता वर्तते, अथ च ज्ञापकता वर्तते। इत्यादि रीत्या लक्षण हेतु कारण इत्येषां मध्ये कश्चन भेदः कर्तव्यः। कर्मप्रवचनीय संज्ञा प्रसंगे द्वितीयं सूत्रमस्ति तृतीयार्थे इति। तृतीयार्थे इत्यत्र पदद्वयं, तृतीयायाः अर्थे अर्थः तृतीयार्थः, तस्मिन् तृतीयार्थे। तो तृतीया इत्येकं पदम्, अर्थे इति अपरं पदं। तत्र तृतीया पदेन किं गृह्यते, यतोहि कर्तृकरणयोस्तृतीया, सहयुक्ते प्रधाने तृतीया, अतः तृतीया पदं तृतीया विभक्ति प्रयोजक पदे लाक्षणिकम्। तृतीयार्थे इत्यत्र यत् तृतीया इति पदं तच्च तृतीया इति पदं तृतीया
विभक्ति प्रयोजक पदे लाक्षणिकम। तो तृतीया विभक्ति प्रयोजकम पदम विद्यते सह इति सह युक्ते प्रधाने। अथ च एवंच तृतीय शब्दस्य अर्थः तृतीय शब्दः लक्षणया सह शब्दस्य बोधकः अपरंच अर्थे विद्यते अर्थात तृतीयार्थे अर्थात सहार्थे। यत्र सहार्थः सहार्थः द्योत्यः भवति यत्र सहार्थः क्रिया निरूपित संबंधः द्योत्यः भवति तत्र कर्म प्रवचनीय संज्ञा अनु इत्यस्य भवति। यथा नदीम अनुवसिता सेना, नदीम अनुवसिता सेना सेना अथ च नद्योः अपि च सेना वासस्य च किं गम्यते सेनावासयोर्मध्ये सहार्थत्वं नहीं नदीवासयोर्मध्ये सहार्थत्वं गम्यते। केनचित् पृष्टं यत् कियत् पर्यन्तं सेना आसीत् अन्येन उत्तरं दत्तं यत् नदी पर्यन्ता सेना आसीत्। तो यदा नदी पर्यन्ता सेना आसीत् तदा नद्या सह सेनायाः सहार्थत्वं सहार्थवासः द्योत्यते। अतः अत्र वासरूपाया क्रिया तया क्रिया निरूपितः यः सम्बन्धः तत्सम्बन्धस्य द्योतकः भवति। द्योतकः अस्ति अनुशब्दः। अतः अनुशब्दस्य कर्मप्रवचनीय संज्ञा कर्मप्रवचनीय संज्ञकेन अनुशब्देन सह यस्य प्रातिपदिकार्थस्य अन्वयः तत्प्रतियोगिभूत प्रातिपदिकात् द्वितीया विभक्ति नदीम अनुवसिता सेना। तृतीयं सूत्रमस्ति कर्मप्रवचनीय संज्ञकस्य हीने। हीन इत्यस्य कः अर्थः? हीनत्वं नाम अपकृष्टत्वम्। अपकृष्टता च यद् किंचित् उत्कृष्टता निरूपिता एव भवति। यतोहि यथा कश्चन कथयति अयम् अपकृष्टः, कस्य अपेक्षया अयम् अस्मिन् मासपिण्डे अस्मिन् यत् अपकृष्टत्वं विद्यते सा च अपकृष्टता किं निरूपिता। यतोहि अपकृष्टता सदैव उत्कृष्टता निरूपिता ही भवति, उत्कृष्टता च अपकृष्टता निरूपिता भवति। अतः अपकृष्ट उपकृष्टयोर्मध्ये निरूपक भावः संबन्धः।